नमस्कारः। व्याख्यानस्य प्रथमे दिवसे वयम् अद्य लघुसिद्धान्तकौमुदीं पठामः। तर्हि सर्वप्रथमं व्याकरणं किम् इति ज्ञानम् अनिवार्यं वर्तते। पठनीयाः विषयाः अद्य अधोलिखितानि सन्ति। व्याकरणं किम्? लघुसिद्धान्तकौमुद्याः विषयः प्रत्याहारसूत्राणि इत्संज्ञासूत्राणि च। इतः परं सर्वप्रथमं व्याकरणस्य ज्ञानं अनिवार्यं वर्तते। तर्हि व्याकरणस्य का परिभाषा, किमस्य प्रयोजनं, किमस्य लक्षणं? व्याकरणं वेदेषु समलङ्कृतः अस्ति। षट्सु वेदाङ्गेषु व्याकरणम् एकं महत्त्वपूर्णं वेदाङ्गं वर्तते। मुखं व्याकरणं स्मृतं। व्याक्रियन्ते व्युत्पाद्यन्ते शब्दानेनिति व्याकरणं। येन प्रकृतिप्रत्ययो क्रियते तर्हि तद् व्याकरणम् उच्यते। महर्षि पतञ्जलिनापि उक्तं लक्ष्यलक्षणे व्याकरणं। लक्ष्यं लक्षणम् उभये मिलित्वा व्याकरणं सम्पद्यते। लक्ष्यं शब्दः, सूत्रं च लक्षणम् इति। संस्कृतभाषायाः सम्यक् अध्ययनाय संस्कृतव्याकरणस्य ज्ञानम् अनिवार्यं वर्तते। आचार्यपाणिनिरचित अष्टाध्यायी व्याकरणग्रन्थः संस्कृतभाषायाः एकम् अनुपमं रत्नम् अस्ति। पाणिनेरनन्तरं कात्यायनमुनिरभवत्, यः अष्टाध्यायीग्रन्थे वार्तिकनियमान् अरचयत्। एतद् अनन्तरं महर्षि पतञ्जलिः पाणिनिव्याकरणम् अभिलक्ष्य महाभाष्यं प्रणीतवान्। इत्थं व्याकरणशास्त्रे पाणिनि, कात्यायन, पतञ्जलि एतत्त्रय मुनित्रय अभिधानेन लोके प्रसिद्धिम् अवापः। अथ लघुसिद्धान्तकौमुदी। बालादीन् सौकार्येण व्याकरणशास्त्रे प्रवेशं कारयितुम् आचार्यवरदराजः लघुसिद्धान्तकौमुदीं, मध्यसिद्धान्तकौमुदीं, सारसिद्धान्तकौमुदीं च रचितवान्। भवान् व्याकरणशास्त्रे आचार्यभट्टोजीदीक्षितस्य शिष्यः आसीत्। आचार्यभट्टोजीदीक्षितः व्याकरणशास्त्रस्य प्रकाण्ड आचार्यः आसीत्। भवतः पितॄणां दुर्गातनयः आसीत्। लघुसिद्धान्तकौमुदी अद्यत्वे सुप्रसिद्धः ग्रन्थः वर्तते, यः प्रायः सर्वत्र विद्यालयेषु, महाविद्यालयेषु, विश्वविद्यालयेषु च व्याकरणपठनपाठनस्य मुख्यग्रन्थः अस्ति। इतः परं प्रत्याहारसूत्राणि। कस्यापि भाषायाः सम्यक् ज्ञानस्य कृते तस्य वर्णमालायाः ज्ञानं परम् अनिवार्यम् अस्ति। तर्हि व्याकरणविषये, संस्कृतभाषायाः विषये प्रत्याहारसूत्राणि महत्त्वपूर्णानि सन्ति। प्रत्याहारसूत्राणि संक्षेपेण रोचकतया च व्याकरणशास्त्रस्य रचनार्थं महर्षि पाणिनि इमानि सूत्राणि महेश्वरात् प्राप्तवान्। ऐ ऊण्, ऋ ऋक्, ए ओङ्, ऐ औच्, हय वरट्, लण्, यम् गणनं, झ भय, घड धश, ज ब गड दश, ख फ छ ठ त च ट त व, क प य, श ष स र, ह ल। एतेषां 14 माहेश्वरसूत्राणाम् उच्चारणम् अपि महत्त्वपूर्णम् अस्ति। तर्हि एतेषां 14 माहेश्वरसूत्राणाम् उच्चारणम् एकवारं पुनः वयं कुर्मः। ऐ ऊण्, ऋ ऋक्, ए ओङ्, ऐ औच्, हय वरट्, लण्, यम् गणनं, झ भय, घड धश, ज ब गड दश, ख फ छ ट त व च ट त व, क प य, श ष स र, ह ल इति। माहेश्वरसूत्राणि सूत्राण्यादि संज्ञार्थानि, अर्थात् एतेषां सूत्राणां महेश्वरसूत्राणि, शिवसूत्राणि, प्रत्याहारसूत्राणि इत्यादयः नामानि सन्ति।
येषाम् अन्त्यः इत् अर्थात एतेषां 14 सूत्राणाम् अन्त्यः वर्णः इत्संज्ञकः अस्ति। हकारादिषु अकार उच्चारणार्थ अत्र लण् मध्ये तु इत्संज्ञकः। लण् इति षष्ठसूत्रे अकारः इत्संज्ञकः अत्र इति प्रत्याहार निर्माण विधि। अथ वयं प्रत्याहार निर्माण विधि पठामः। सर्वप्रथम एकं सूत्रम् अस्ति यत् हलन्त्यम्। हलन्त्यं किम्? हल् इति प्रथमान्तम्, अन्त्यम् इति प्रथमान्तम्। एवं द्विपदम् इदं सूत्रम्। उपदेशे अन्त्यं हलित् स्यात्। उपदेशः किम्? उपदेशः आद्योच्चारणम्। यत्किञ्चिदपि महर्षि पतञ्जलि, पाणिनि, कात्यायन उक्तवन्तः ते उपदेशाः सन्ति। सूत्रेषु अदृष्टपदं सूत्रान्तम् अनुवर्तनीयं सर्वत्र। यथा वयम् अस्मिन् सूत्रे उपदेश अनुनासिको इति सूत्रतः उपदेश इत् इति द्वयोः पदयोः अनुवृत्ति कुर्मः। एवं यथा ऐ ऊण् इत्यस्मिन् उदाहरणे अ इ उ ण इति अन्तिमवर्णः ण अस्ति। अतः प्रकृतसूत्रेण न वर्णस्य इत्संज्ञा भवति। इतः परम् अयं सूत्रः इत्संज्ञाविधायकं सूत्रम् अस्ति। अदर्शनं लोपः। न दर्शनमिति अदर्शनम्। अदर्शनं प्रथमान्तं, लोपः अपि प्रथमान्तम् इति द्विपदम् इदं सूत्रम्। प्रसक्तस्य अदर्शनं लोपसंज्ञं स्यात्। अर्थात् पूर्वविद्यमानस्य वर्णस्य इत्संज्ञा अर्थात् अनन्तरे लोपः प्रकृतसूत्रेण भविष्यति इति लोपसंज्ञाविधायकं सूत्रमिदम्। इतः परं तस्य लोपः। तस्य लोपः अस्मिन् सूत्रे तस्य षष्ठ्यन्तं लोपः इति प्रथमान्तम्। द्विपदम् इदं सूत्रम्। तस्येतो लोपः स्यात्। अर्थात् यस्य हलन्त्यं सूत्रेण इत्संज्ञा भवति तस्य वर्णस्य अनेन सूत्रेण लोपः भविष्यति। यथा णादयो णाद्यर्थः इति इदं सूत्रं विधिसूत्रमपि कथ्यते। सम्पूर्णसंज्ञाप्रकरणे इदं केवलम् एकं सूत्रमस्ति लोपविधायकम्। इतः परम् आदिरन्तेन संहिता। आदिरन्तेन संहिता अन्त्येन संहिता इति। आदि प्रथमान्तम्, अन्त्येन इति तृतीयान्तम्, सः इति अव्ययपदम्, एता इति तृतीयान्तम्। अनेकपदम् इदं सूत्रम्। अन्त्येनेता संहिता। आदिर्मध्यगानां स्वस्य च संज्ञा स्यात्। अर्थात् अन्त्येन सहित आदिमध्यवर्णानां विधायकम् इति सूत्रम्। यथा अण् इति इत्यस्मिन् उदाहरणे अ इ उ केवलं त्रय एव वर्णानां गणना भवति। अतः एवमेव अच्, हल्, अल् इत्यादयः। तद्यथा अच् इत्यनेन सर्वे अपि स्वरवर्णा अ इ उ रि ऋ ए ऐ ओ औ इति। इतः परं हल् इत्यनेन सर्वे अपि व्यञ्जनवर्णाः। इक् इत्यनेन इ उ रि ऋ इत्थमेव अन्ये अपि 43 प्रत्याहाराणां निर्माणं कर्तव्यम्। एवमेव उक् प्रत्याहारे अ उ रि ऋ इति, एङ् प्रत्याहारे ए ओ, इच् प्रत्याहारे इ उ रि ऋ ए ओ ऐ औ, एच् प्रत्याहारे ए ओ ऐ औ, ऐच् प्रत्याहारे ऐ औ, यण् प्रत्याहारे य व र ल। एवमेव अट् इत्यनेन अ इ उ ण रि ऋ ए ओ ऐ औ ह य व र ट इति संज्ञकः अत्र।
इन् इत्यनेन इ उ ण रि रि ए ओ ऐ औ ह य व र ल। झष् इत्यनेन झ भ घ ढ ध। जश् इत्यनेन ज ब ग ड द। वश् इत्यनेन व ग ड द। शर् इत्यनेन श श स। एवमेव शल् श श स ह। इतः परं संक्षिप्तरूपेण 43 प्रत्याहारसूत्राणि अण् अक् इक् उक् एङ् अच् इच् एच् ऐच् अट् अण् इण् यण् अम् यम् यय् ङम् यय् झष् भष् अश् हश् वश् जश् झष् बश् छौ यय् मय् झय् खय् चय् यर् झर् खर् चर् शर् अल् हल् वल् रल् झल् शल् इति। एतदनन्तरम् अथ इत्संज्ञासूत्राणि। उपदेशे अच् अनुनासिको इत् इत्यस्मिन् सूत्रे उपदेशे सप्तम्यन्तम् अच् प्रथमान्तम् अनुनासिकः प्रथमान्तम् इतः अपि प्रथमान्तम् अनेकपदम् इदं सूत्रम्। उपदेशे अच् अनुनासिको इत्संज्ञा स्यात्। उपदेशः किम्? धातुसूत्रगणोणादि वाक्यलिङ्गानुशासनम् आगम प्रत्यादेशा उपदेशाः परिकीर्तिताः। अर्थात् धातुसूत्रगणोणादि वाक्यलिङ्गानुशासन आगम प्रत्यादेश इत्यादयः उपदेशाः उच्यन्ते। एवं ये वर्णाः आचार्यपरम्परायाः अनुनासिकाः सन्ति केवलं तेषाम् एव अच् अचानाम् अनुनासिकसंज्ञा वर्तते। अतः अस्मिन् उदाहरणे एधा धकारोत्तरवर्ती अकारः अनुनासिकः अस्ति। अतः अस्य अनुनासिक अकारस्य इत्संज्ञा प्रकृतसूत्रेण भविष्यति। अवशिष्टं किम् अत्र? एध इति। इतः परम् आदिर्युटुडुवः अन्यः सूत्रः। आदिरिति प्रथमान्तम् यीटुडु अपि प्रथमान्तम् इति द्विपदम् इदं सूत्रम्। आदिशब्दः प्रत्येकम् अभिसम्बध्यते अत्र। अर्थात् आदिशब्दः प्रत्येकं वर्णस्य सम्बन्धितम् अस्ति अत्र। अतः यी टु डु इत्येतेषां समुदायानाम् आदितो वर्तमानानाम् इत्संज्ञा भवति। अर्थात् यी टु डु इत्येतेषां वर्णसमुदाय यस्य कस्यापि धातौ आदौ भविष्यति तर्हि तेषां वर्णसमुदायानां प्रकृतसूत्रेण इत्संज्ञा भविष्यति। यथा यी भिदा इत्यस्मिन् उदाहरणे भिद् धातुः अस्ति। भिद् धातौ पूर्वः यी इति वर्णसमुदायः वर्तते। यी वर्णसमुदायस्य इत्संज्ञा प्रकृतसूत्रेण अर्थात् आदिर्येटुडुव सूत्रेण भविष्यति। यस्य इत्संज्ञा भविष्यति तर्हि तस्य लोपः सूत्रेण लोपः भविष्यति। शब्दः किं निष्पन्नः अत्र? भिन्नः इति। भिद् धातुनः क्तप्रत्ययोगेन भिन्नः शब्दः भविष्यति। एवमेव टु वेप्रे। टु वेप्रे वेप्र धातौ पूर्वः टु वर्णसमुदायः अत्र वर्तते। तर्हि टु वर्णसमुदायस्य इत्संज्ञा आदिर्येटुडुव सूत्रेण भविष्यति। एवं वेपथुः शब्दः निष्पन्नो अत्र। एवमेव डुपचश् इत्यस्मिन् उदाहरणे अपि डु इति वर्णसमुदायः पचश् धातौ पूर्वः वर्तते। तर्हि डु वर्णसमुदायस्य इत्संज्ञा आदिर्येटुडुव सूत्रेण भविष्यति। एवं यस्य इत्संज्ञा भविष्यति
तर्हि तस्य लोपः सूत्रेण भविष्यति। एवम् इतः परं सूत्रे अस्मिन् शः प्रथमान्तं प्रत्ययस्य षष्ठ्यन्तम् इति द्विपदम् इदं सूत्रं शकारः प्रत्ययस्य आदिरित्संज्ञो भवति, अर्थात् प्रत्ययस्य आदौ वर्तमान शकारस्य इत्संज्ञा प्रकृतसूत्रेण भविष्यति। यथा जल्प धन शाकन उदाहरणे अस्मिन् जल्प धातोः सह शाकन प्रत्यय अस्ति, तर्हि जल्प धन शाकन शाकन प्रत्यये अस्मिन् शकार प्रथमो वर्णः अस्ति, अतः शकारस्य इत्संज्ञा प्रकृतसूत्रेण श प्रत्ययस्य इति सूत्रेण भविष्यति। यस्य इत्संज्ञा अस्ति तस्य लोपः अपि अस्ति, तर्हि तस्य लोपः सूत्रेण भविष्यति। अत्र शब्दः किं निष्पन्नः? जल्पाकः। एवमेव भिक्षाकः भिक्ष धन शाकन। अस्मिन् उदाहरणे शाकन प्रत्यय अस्ति, तर्हि शाकन प्रत्यये प्रथमो वर्णः शः शकारः अस्ति, अतः शकारस्य इत्संज्ञा प्रकृतसूत्रेण भविष्यति। किम् अवशिष्टम्? आकन् इति भिक्षाक। एवमेव इतः परं चूटुसूत्रः वर्तते। चूटुसूत्रे चवर्ग टवर्गौ प्रत्ययस्य आदि इत्संज्ञौ भवतः, अर्थात् चवर्गः च छ ज झ ञ ट ठ ड ढ ण एतेषां वर्णानां कोऽपि वर्णः यदि कस्यापि सूत्रस्य आदौ वर्तते तर्हि तस्य वर्णस्य इत्संज्ञा प्रकृतसूत्रेण भविष्यति। यथा ब्राह्मण धन जस्। सुप् प्रत्याहारे जस् प्रत्यय प्रथमा विभक्ति बहुवचने अस्ति, तर्हि जस् प्रत्याहारे प्रथमो वर्णः जकार अस्ति, अतः जकारस्य इत्संज्ञा चूटुसूत्रेण भविष्यति। शब्दः निष्पन्नः ब्राह्मण। एवमेव राम धन जस् रामः, बालक धन जस् बालकाः। इतः परं लशकु तद्धिते। सूत्रे अस्मिन् लशक्व प्रथमान्तं तद्धिते सप्तम्यन्तं द्विपदम् इदं सूत्रं तद्धित वर्जितस्य प्रत्ययस्य आदितो वर्तमानाः लकार शकार कवर्गान् इत्संज्ञा भवन्ति, अर्थात् तद्धित प्रत्ययम् उच्छित्वा प्रत्ययस्य आदौ यदि लकार शकार कवर्गान् क ख ग घ ङ इति एतेषां वर्णानां कोऽपि वर्णः भवेत् तर्हि तस्य वर्णस्य इत्संज्ञा लशक्व तद्धिते सूत्रेण भविष्यति। यथा नन्द धन ल्युट्। उदाहरणे अस्मिन् ल्युट् प्रत्ययः वर्तते। ल्युट् प्रत्यये ल आदौ वर्णः, अतः लशक्व तद्धिते सूत्रेण प्रथमवर्णस्य इत्संज्ञा भवति। किम् अवशिष्टं? युट् इत्यस्मिन् अवशिष्ट प्रत्यये ट टकारस्य इत्संज्ञा हलन्त्यं सूत्रेण भविष्यति। युवर्णसमुदायस्य आदेशः भवति अन् युवर्णाकौ सूत्रेण इति नन्द धन अन् किम् अभवत्? नन्दनः। एवमेव पच् धन शप् धन तिप् इत्यस्मिन् उदाहरणे पच् धातोः शप् च तिप् प्रत्ययः वर्तते, तर्हि शप् प्रत्यये शकारः वर्तते। शकारस्य लोपः लशको तद्धिते सूत्रेण भविष्यति, अतः यस्य लोपः भविष्यति तस्य लोपः इत्यनेन सूत्रेण लोपः भविष्यति। किं सिद्धं? पचति। एवमेव भुज् धन क्तः इति क्तः प्रत्ययः अस्ति। अत्र क्तः प्रत्यये प्रथमो वर्णः क, अतः ककारस्य इत्संज्ञा लशक्व तद्धिते सूत्रेण भविष्यति। यस्य इत्संज्ञा भविष्यति तस्य लोपः सूत्रेण लोपः भविष्यति। अतः किं निष्पन्नं? भुक्तः। एवमेव उपसंहारः।
एवं संस्कृतव्याकरणे प्रत्याहारसूत्राणि अतीव महत्त्वपूर्णानि सन्ति। इमानि 14 सूत्राणि संस्कृतवाङ्मयस्य आधारभूतानि सन्ति। एतेषां विना वयं संस्कृतभाषायाः अध्ययनं कर्तुं न शक्नुमः। अतः उपसंहारे वयम् इदं केवलं कथयितुं समर्थाः यत् संस्कृतव्याकरणे प्रवेशं कारयितुं 14 सूत्राणि महत्त्वपूर्णानि सन्ति। अतः इत्यनेन सम्पन्नम् आयाति इत्संज्ञाप्रकरणम् इदं। श्वः संज्ञाप्रकरणम् आदाय पुनरागमिष्यामः। भवेत् तावत् शुभमङ्गलम्।